फ्रेंड्स वेलकम टू माय चैनल ए टू जेड अनु मेक स्मार्ट रोज शिवनी अंग पूजा ओम महेश्वराय नमः पादो पूजयामि ओम ईश्वराय नमः यज्ञम पूजयामि ओम कामरूपाय नमः जानुनी पूजयामि ओम हराय नमः उरु पूजयामि ओम त्रिपुरान्तकाय नमः गुहं पूजयामि ॐ भवाय नमः कटिं पूजयामि गङ्गाधराय नमः ॐ महादेवाय नमः उदरं पूजयामि पशुपतये नमः हृदयं पूजयामि पिनाकिने नमः हस्तं पूजयामि शिवाय नमः भुजौ पूजयामि ॐ शितिकण्ठाय नमः कण्ठं पूजयामि ॐ विरूपाक्षाय नमः मुखपूजयामि ॐ त्रिनेत्राय नमः नेत्रे पूजयामि ॐ त्रिनेत्राय नमः नेत्राणि पूजयामि ॐ रुद्राय नमः ललाटं पूजयामि ॐ श्वराय नमः शिरः पूजयामि ॐ शर्वाय नमः

ॐ शिवाय परमात्मने नमः कर्पूरगौरं करणावतारं संसारतारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे ಿ ಸಹಿತ ನಮಿ ಓಂ ಊರ್ಧ್ವ ನಮಃ ಊರ್ಧ್ವಲಿಂಗಾ ನಮಃ ಓಂ ಹಿರಣ್ಯಾ ಹಿರಣ್ಯಲಿಂಗಾ ನಮಃ ಓಂ ಸುರ್ಣಾಯ ನಮಃ ಸುವರ್ಣಿಂಗಾಯ ನಮಃ ಓಂ ದಿವ್ಯಾ ದಿವ್ಯಲಿಂಗಾ ನಮಃ ಓಂ ಭವಾ ನಮಃ ನಮಃ ಓಂ ಜ್ವಾ ನಮಃ ಜ್ವಲಿಂಗಾ ನಮಃ ಓಂ ಆತ್ಮನ್ಯೇ ನಮಃ ಆತ್ಮಲಿಂಗಾಯ ನಮಃ परमाय नमः परमलिङ्गाय नमः ॐ नमः पार्वतपते नमः ॐ नमः शिवाय नमः ॐ शिवाय नमः ॐ शम्भवे नमः ॐ शशिशेखराय नमः ॐ महेश्वराय नमः ॐ पिनाकिने नमः ॐ वासुदेवाय नमः ॐ विरूपाक्षाय नमः ॐ नीललोहिताय ॐ शूलपाण्ये नमः ॐ विष्णुवल्लभाय नमः ॐ अम्बिकानादाय नमः ॐ भक्तवच्चलाय नमः ॐ शर्वाय नमः ॐ शिदिकण्ठाय नमः ॐ मुग्राय नमः ॐ कामर्ये नमः ॐ गङ्गाधराय नमः ॐ कालकालाय नमः ॐ भीमाय नमः ॐ मृगप्राण्ये नमः ॐ कैलासवासिन्ये नमः ॐ कठोराय नमः ॐ ऋषङ्काय नमः ॐ भस्मतुलितविग्रहाय नमः ॐ सर्वमयाय नमः ॐ मणीश्वराय नमः ॐ परमात्मन्ये नमः ॐ हविषस्ये नमः ॐ सोमाय नमः ॐ सदाशिवाय नमः ॐ वीरभद्राय नमः ॐ कपर्दिन्ये नमः ओं शङ्कराय ॐ कट्वाङ्गिन्ये नमः ॐ शिपिविष्टाय नमः ओम श्री कंटा नम ओं भवाय नम ओं त्रिलोकेशा नम ओं शिव प्रिया नम ओं कपालिन्े नम ओं अंधकासुरसुदनाय नम ओं ललाटाक्षा नम ओं कृपा निधे नम ओं परशुहस्ताय नम ओं जटाधराय नम ओं कविछिन्े नम ओं त्रिपुरांतकाय नम ओं ऋषभरूढ़ाय नम ओं सोम प्रियाय नम त्रयमूर्ते नम ॐ सर्वज्ञाय नमः ॐ सोमसूर्याग्निलोचनाय नमः ॐ यज्ञमयाय नमों पञ्चभक्ताय नमो विश्वेश्वराय नमो गणनादाय नमः ॐ प्रजापते नमो दुर्धराशाय नमः ॐ गिरीशाय नमः ॐ भुजङ्गभूषणाय नमः ॐ गिरिध्वहिन्ये नमः ॐ कृतिवासस्त्ये नमः ॐ भगवते नमः ॐ मृत्युञ्जयाय नमः ॐ जगद्व्यापिन्ये नमः ओम व्योम केशा नम ओं चार्विक्रमाय नम ओम भूतपते नम ओं महिर्भुद्भुनिया नम ओम अष्टमूर्ते नम ओं सात्विकाय नम ओं शुद्ध विग्रहाय नम ओं शाश्विताय नम ओम अचा नम ओम मृढ़ाय नम ओं देवाय नम ओम अज्ञा नम ओं पुष्पिदे नम ओं ओं दक्षद्वर नम ओं भगनेत्रिदे नमो साहस नम ఓం అపవర్గప్రాయ నమోం తారకాయ నమ ఓం హిరణ్యరేతాయమ గిరిప్రియాయమరాత ఓం ప్రమదారియమ సూక్ష్మతనవే నమ ఓం జగద్వే నమ మహాసేన జనకాయ నమ ఓం రుద్రాయ స్థాన ओम दिगंबराय नम ओम अनेकाे नम ओम शुद्ध विग्रहाय नम कंड खंडपरशु नम ओम पाश विमोचकाय नम ओम पशुपते नम ओम महादेवाय नम ओम अव्यग्रय नम हराय नम सहस नम ओम अनंतकाय नम ओम पर ॐ मङ्गलं भगवान् शम्भु मङ्गलं मङ्गलं ऋषभध्वजा मङ्गलम् मङ्गलं पार्वतीनाथमङ्गलम् भक्तवात्सलमङ्गल हर महादेव शम्भो शङ्कर शिवा अष्टोत्तरशतनामवी नानाविधपरिमिल पत्रपुष्पपूजाम् समर्पयामि ॐ नमः शिवाय नमः महादेव शम्भो शङ्कर कैलासवास पार्वतीपरमेश्वर शरणन्दार्पणमस्तु अष्टोत्तरशतनामवळि

ॐ बीजं ह्रीं शक्तिः क्रों कीलकं मम मनोभीष्टं सिद्धर्दे जपविनियोगः हमृत्यादि षडैर षडङ्गा अन्यासः ध्यानम् शान्तं पद्मासनास्तं शशिधरं मकुटं पञ्चव्रक्तं त्रिनेत्रं शूलं वज्रं च खड्गं परशुमा दक्षभागे वाहनन्तम् षडानां प्रलयम् आहुतं वहं साकुशं वामवागे नाना अलङ्कारयुक्तं स्फटिकमनिवयं पार्वतीश नमामि दूर्वास उवाच प्रणम्यं शिरसा सर्वा देवं स्वयं परमेश्वरम् एकं सर्वगतं देवं सर्वदेवामयं विभुम् रुद्रवर्म प्रवक्षा अंग प्राण सेहोरात्रि रक्षा निर्मितं पुरा रुद्रे जाग्रद्वो हरा सदा शिरो मे ईश्वर नेत्रत्रयो तो लाट लीलो ने पा मुख महेश कर्णो पात मे शंबुरा शंभुरना निका सदाशिवीश पात मे जिह्वा मोटंबिपति पात मे

ಮಾರ್ಗೇ ತ್ರಾಹಿ ಇತ್ಯದೇ ಾ ವೃಷಭ್ರಕವಚಂ ಪವಿತ್ರ ಮಹಾ ಪ್ರೂರ್ವಾ ಮುಲ್ಪ್ಯಾತಿ ಸವಿಚಿತ್ ಪ್ರೋಣತೆ ಪರಮ್ಯ ಪುಣ್ಯವರ್ಧನ ವಿಧ್ಯಾತಿಭತೆ ವಿಧ್ಯಾ ಧನಾಾರ್ಭೇದ

नमस्करोमि देवस्य त्राहि मम जगदीश्वर शत्रुमध्ये सभा मध्ये ग्राममध्ये गृहान्तरे गमनागमने चैव त्राहि मम भक्तवचल त्वां चित्तं त्वां मानसं च त्वां बुद्धिं स्वां पारायणं कर्माणां जरा सर्व जरा सर्वशत्रूणा परिवर्तयापि सर्वव्याधिनिवा निवारकम् अस्य रुद्रलोकं च गतिं श्रीरुद्रलोकं सह गच्छतो गच्छतोन्मा इति इति श्रीस्कान्दपुराणे दूर्वासप्रोक्तं श्रीरुद्रकवचम् ॐ नमः शिवाय नमः शिवार्पणमस्तु ఎంత కష్టపడినా జీవితంలో పైకి రాలేకపోతున్నామని చింతిస్తున్నారా అంతు చిక్కని ఆరోగ్య అనారోగ్య సమస్యలతో బాధపడుతున్న రుణ బాధలతో బాధపడుతున్న అనునిత్యం శక్తివంతమైన ఈ శివ పంచాక్షరి స్తోత్రం ఎవరైతే పఠిస్తారో తప్పకుండా వాళ్ళకి ధన సమృద్ధి ఆరోగ్యము అన్నీ సిద్ధిస్తాయి అపారమైన శివకృప కటాక్షము సిద్ధిస్తుంది ॐ नमः शिवाय ॐ नमः शिवाय ॐ नमः शिवाय ॐ नमः शिवाय नागेन्द्रहाराय त्रिलोचनाय भस्माङ्गराय माहेश्वराय नित्याय शुद्धाय दिगम्बराय तस्मै नकाराय नमः शिवाय ॐ नमः शिवाय ॐ नमः शिवाय ॐ नमः शिवाय ॐ नमः शिवाय सलिला चन्दना चर्चिताय नन्दीश्वरा ब्रह्मदानादा महेश्वराय मंदार बहु मकाराय नमः शिवाय ओम नम शिवाय नम शिवाय नम ओम नम शिवाय नम नमः नम शिवाय नम शिवाय शिवाय गौरी वदनाब्ज वृन्द सूर्याय त्वरनाशकाय श्रीनीलकण्ठाय वृषभध्वजाय तस्मै शिकाराय नमः शिवाय ॐ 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 नमः शिवाय मुनीन्द्र देवता मुनीन्द्रादेवता चित्तशेखराय वैश्वानरलोचनाय तस्मै वकाराय ॐ नमः शिवाय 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 यज्ञस्वरूपाय जटाधराय िनाकहस्ताय सनातनाय दिव्याय देवाय दिगम्बराय तस्मै अकाराय नमः शिवाय ॐ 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 नम शिवाय ఓం నమ శివాయ పంచాక్షరమిదం పుణ్యం యాపటే ధ్వం సన్నిధో శివలోకమవా పుణౌతి శివేనం సహమోదదే ఓం నమ శివాయ ఎంతో శక్తివంతమైన ద్వాదశ జ్యోతిర్లింగాలు అంటే పన్నెండు స్వయంభు జ్యోతిర్లింగాలను ఒక నామాలు ఏమిటో తెలుసుకుందాం शौरराष्ट्रा सोमनाथं च श्रीशैलमल्लिकार्जुनं भुजयानं महङ्काल ओङ्कारमलेश्वरं केदारां हिमोत्पुष्टं डाकिनीनां भीमशङ्करं नागेशं द्वारकामने सेतुबन्दे तु रामेशं वाराणा सन्तु विश्वेशं तटे वैद्यनादे चित्रभौमं नागेशं दारकावने सेतुवन्दे तु रामेशं वृष्णेषु विशालयम् एतत्यानि ज्योतिर्लिङ्गा सायंकालपटेन्नरसप्तजन्मं कृतपापसंस्मरणं विनिष्यते ॐ नमः शिवाय नमः